मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य नैव मुनित्रयं नमस्कृत्य तदुक्तिः इदानीं स्थानञ्च प्रसङ्गः इत्युक्तवन्तः। स्थानञ्च प्रसङ्गः इति अर्थात् यद्यपि षष्ठीस्थाने योग इति सूत्रं वर्तते। षष्ठीस्थाने योग इत्यत्र स्थाने इत्यस्य प्रसज्यप्रसञ्जकभावः अर्थः। प्रसङ्गः नाम तत्र प्रसज्यप्रसञ्जकभावः सम्बन्धः अर्थः इति स्वीकृतः। स्थानञ्च प्रसङ्ग इदानीं प्रसङ्गः इति वक्ति। तथा च तत्र षष्ठीस्थाने योग इत्यत्र तावत् स्थाने अर्थात प्रसंगे तस्मिन् वाचकतया योगः यस्याः सा स्थाने योगः इति तत्र निपातनात् सप्तमी तथैव तिष्ठति स्थाने योगः इत्येव। अत्र यद्यपि षष्ठी विभक्तेः अर्थाः एकशताधिकम् अर्थाः तत्र अर्थः निर्धारितः भवति। कुत्र इदानीम् उदाहरणार्थं दशरथस्य पुत्रः इति यदि वदामः, दशरथस्य पुत्रः रामः इति, तत्र जन्यजनकभावः सम्बन्धः। एषः रामः जन्यः, जनकः पिता दशरथः वर्तते इति। एवमेव दशरथस्य पत्नी कैकेयी इति यदि वदामः, दशरथस्य एवं कैकेय्याः अपि सम्बन्धः दाम्पत्यसम्बन्धः इति ज्ञायते। एवमेव यदि वयं दशरथस्य हस्तः इति वदामः तर्हि तत्र किं भवति, दशरथस्य एवं हस्तस्य च अवयव अवयवी भावसम्बन्धः इति सर्वत्र सम्बन्धः निर्धारितः भवति। परन्तु यत्र सम्बन्धः न निर्धारितः अर्थात् न निर्धारितः अनिर्धारितः, अनिर्धारितः सम्बन्धविशेषः यस्याः सा अनिर्धारितसम्बन्धविशेषः का सा षष्ठी इत्यर्थः। षष्ठी अनिर्धारितः सम्बन्धविशेषः यस्याः सा का षष्ठी इति। अर्थात् यत्र सम्बन्धः न निर्धारितः तत्र स्थाने इति योग, स्थाने योग अर्थात् स्थाने इति सप्तम्यन्तं पदम् उपतिष्ठते इत्यभिप्रायः। तथा च तस्य उदाहरणं भवति इकः यणचि इति। इको यणचि, इकः स्थाने यण् स्यात् इत्यर्थः। इकः स्थाने यण् स्यात् इत्युक्ते इक् स्थाने, स्थानं नाम अर्थात् तत्र यः गच्छति तत् स्थानम् इति कथ्यते, सः स्थानम् इति। अर्थात् इक् गच्छति तत् स्थानं भवति, यः आयाति यण् आयाति, तथा च यण् आदेशः इति कथ्यते। तथा च यः गच्छति तत् स्थानम् इति स्थानी इति कथ्यते। यः वर्णः आगच्छति सः आदेशः इति कथ्यते। तथा च इक् स्थानं स्थानी भवति, यण् आदेशः भवति इत्यभिप्रायः। तथा अयमेव प्रसज्यप्रसञ्जकभावः सम्बन्धः इति कथ्यते। एवञ्च अत्र अनिर्धारित यतः तत्र इकः स्थाने यण् स्यात्, इकः यण् स्यादित्युक्ते इकः यण् स्यादित्युक्ते कुत्र भवति, अन्त्ये भवति वा आदौ भवति वा अधिकरणार्थे भवति, अर्थात् इगुपरि एव भवति वा, कथं ज्ञायते अस्माकम्। अतः तत्र सम्बन्धः न निर्धारितः इति कृत्वा अत्र किं भवति, अनिर्धारितसम्बन्धविशेषा षष्ठी वर्तते इकः इति। अतः तत्र स्थाने योगः भवति, स्थाने इति सप्तम्यन्तं पदम् आयाति। तथा च तत्र किं भवति, प्रसज्यप्रसञ्जकभावः। प्रसज्यप्रसञ्जकभावः नाम इकारः इक् स्थानी भवति, यण् आदेशः भवति इत्यभिप्रायः। तथा च इकः स्थाने यण् स्यात् इत्यर्थः, इक् गच्छति यण् आयाति इत्यभिप्रायः। तत्र अनिर्धारितसम्बन्धविशेषा इति कुतः स्वीकरणे, केवलं यत्र षष्ठी तत्र इकः स्थाने योगः बोध्या इति वक्तुं शक्यते खलु इति चेत्,
तर्हि किं स्यात् ऊदुपदायाः गोहः इत्यत्र गोः इति शब्दः गोः हकारान्तः गोः इत्यस्ति गोः इत्यत्र उपदा नाम ओकारः ओकारस्य किं भवति ऊकारः भवति तदा गूढः इति इत्यादि रूपाणि भवन्ति गूढः गूढः क्तप्रत्ययान्तरूपः गूढः इत्यादि रूपाणि एवञ्च गूढः इत्यादि रूपाणि कथं भवति चेत् तत्र उपदायाः ऊकारे सति ऊत्वम् आयाति उपदायाः ऊदुपदायाः गोहः इति गोहः उपदायाः ऊकारः भवति ऊकारः यदि भवति तर्हि किं भवति गूढः इत्यादि रूपाणि सिद्ध्यन्ति परन्तु इदानीं तत्रापि षष्ठी वर्तते गोहः इत्यत्र षष्ठी वर्तते गोहः इत्यत्र षष्ठी वर्तते खलु सा षष्ठी निर्धारितसम्बन्धविशेषः वर्तते तत्र निर्धारितसम्बन्धविशेषषष्ट्याः विशेषषष्ट्याः सत्वात् तत्रापि स्थाने इति स्यात् अर्थात् इदानीं किं भवति अत्र कथं निर्धारितं वर्तते इति चेत् ऊदुपदायाः इति अर्थात् उपदापदसमभिव्याहारेण अस्माकं एवम् अर्थः ज्ञायते एवम् अर्थः अर्थात् उपदा नाम कः भवति इत्युक्ते अन्त्यात् वर्णात् पूर्ववर्णः अन्त्याद् वर्णात् पूर्ववर्णः इति अर्थात् अवयवः इति कश्चन शब्दस्य कस्यचन शब्दस्य अवयवः इति ज्ञायते तथा च अवयवः इति षष्ठी निर्धारित उपदापदसमभिव्याहारात् तत्र किं भवति अस्माकं षष्ठी निर्धारित अवयवषष्ठी इति अवयवविभावसम्बन्धः इति तत्र निर्धारितः वर्तते यदि तत्रापि स्थाने इति स्यात् तर्हि किं स्यात् गोहः स्थाने ऊत् स्यात् इत्यभिप्रायः तथा च गोहः स्थाने ऊत् स्यात् इत्युक्ते इदानीम् इकः स्थाने यण् स्यात् इत्युक्ते किं भवति इक् गच्छति यण् आयाति एवमेव गोहः स्थाने ऊत् स्यात् इत्युक्ते गोहः गच्छति ऊत् आयाति अस्माकं गूढः इत्यादि इष्टरूपाणि न सिद्ध्यन्ति इत्यभिप्रायः अवगतं वा न तथा च एतादृशरूपाणि न सिद्ध्येयुः अतः तत्र किं कर्तव्यं तत्र यत्र सम्बन्धः अर्थात् यत्र सम्बन्धः निर्धारितः तत्र इयं परिभाषा न प्रवर्तते इति वक्तुम् अत एव दीक्षितमहोदयः वृत्तौ अनिर्धारितसम्बन्धविशेषा षष्ठी इत्युक्तवान् यद्यपि तत्र किं भवति उपदायाः इत्यत्रापि षष्ठी वर्तते गोहः इत्यत्र षष्ठी वर्तते एवमेव उपदायाः इत्यत्रापि परन्तु गोहः इति या षष्ठी विद्यते गोहः इत्यत्र षष्ठी निर्धारितसम्बन्धविशेषा षष्ठी विद्यते परन्तु उपदायाः इति या षष्ठी विद्यते तत्र सम्बन्धः न निर्धारितः अतः तत्र उपदायाः इत्युक्ते उपदायाः स्थाने इत्येव अर्थः उपदा नाम का गोः इत्यत्र ओकारः ओकारस्य स्थाने ऊकारः भवति तथा च गूढः इत्यादि इष्टरूपाणि सिद्ध्यन्ति अवगतं वा गोहः इत्यत्र षष्ठी विद्यते सा षष्ठी निर्धारितसम्बन्धविशेषा षष्ठी परन्तु उपदायाः इत्यत्रापि षष्ठी विद्यते सा षष्ठी न निर्धारितः अतः अनिर्धारितसम्बन्धविशेषषष्ट्याः तत्र सत्वात् उपदायाः स्थाने भवति इत्यभिप्रायः तथा च गूढः इत्यादि रूपाणि सिद्ध्यन्ति इत्यभिप्रायः अतः अनिर्धारितसम्बन्धविशेषा षष्ठी इति व्याख्यानं कर्तव्यम् इति ननु स्थानशब्दः आधारवाची लोके प्रसिद्धः यथा शिवस्थानं कैलासः विष्णुस्थानं वैकुण्ठः इत्यादौ एवञ्च अत्रापि आधारवाचित्वं यदि अङ्गीकुर्मः तर्हि इकः यणचि इत्यादौ षष्ट्याः स्थानार्थकत्वे अर्थात् प्रकृत्यर्थस्य निरूपकत्वेन अर्थात् तत्र अधिकरणार्थकत्वं यदि स्वीकुर्मः तर्हि किं स्यात् तत्र
इगधिकरणे इगधिकरणे यण् स्यादिति एवञ्च इकः अधिकरणे इक् तथैव तिष्ठति तदुपरि यण् भवति इत्यर्थः स्यात्। अतः लोकप्रसिद्धार्थकत्वं न स्वीकरणीयम् अपि तु प्रसज्यप्रसञ्जकभावः इत्यर्थः। परन्तु तादृश अर्थः प्रसङ्गार्थकत्वे विवादः वर्तते, नास्ति तादृश अर्थः इति चेत् तत्र वर्तते। कथमिति चेत् दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इत्यत्र दर्भाणां स्थाने इत्यत्र तत्र दर्भाः गच्छन्ति, तत्स्थाने बालतृणानि आगच्छन्ति इत्यभिप्रायः। तथा च प्रसज्यप्रसञ्जकभावः तत्र अर्थः वर्तते, प्रसिद्धः वर्तते इति कृत्वा तत्र प्रसज्यप्रसञ्जकभावः अर्थः एव स्वीकरणीयः इति। एवम् इदानीम् अग्रिमसूत्रं वर्तते स्थानेन्तरतमः इति। इदानीं स्थानञ्च प्रसङ्गः इत्युक्तवन्तः, प्रसज्यप्रसञ्जकभावः इति। इदानीम् अत्र स्थाने अन्तरतमः इति द्विपदात्मकं सूत्रं वर्तते। अस्य सूत्रस्य अत्र अन्तरतमः इत्यस्ति। अन्तरतमः इत्युक्ते अत्र अन्तरशब्दः सदृशपर्यायः, अन्तरशब्दः सदृशपर्यायः। अतिशयितः अन्तरः अन्तरतमः इति। अतिशयितः अन्तरः अन्तरतमः इति तस्य विग्रहवाक्यं। तथा च अन्तरतम अन्तर नाम सादृश्यम् इत्यर्थः, अन्तरतमः नाम सदृशतमः इत्यर्थः। तमप्रत्ययः अतिशयार्थे आगच्छति। तथा च सदृशतमः इति। एवञ्च स्थाने इत्यस्य प्रसङ्गः इत्यर्थः स्वीकृतः। एवञ्च अत्र प्रसङ्गे सति सदृशतमः आदेशः स्यात् इति सूत्रार्थः सम्पद्यते। इदानीम् अत्र अस्माकं स्थाने प्रसङ्गे सति सदृशतमः आदेशः स्यात् इत्यर्थः वर्तते। अस्य इदं सूत्रमपि परिभाषासूत्रं वर्तते, परिभाषासूत्रं। तत्र किं भवति, इदानीम् इको यणचि इत्युक्तवन्तः। इको यणचि इत्यत्र इकः स्थाने यण् स्यात् इत्युक्तवन्तः। परन्तु इकः स्थाने इत्यत्र उदाहरणं किं भवति, सुधी उपास्यः इत्यवस्थायां सुधी इत्यत्र ईकारः वर्तते। ईकारस्थाने यण् स्यात् इत्युक्तवन्तः। यण् नाम यरलव एते वर्णाः। तथा च यरलव इति वर्णेषु कः वर्णः आगच्छति तत्र नियामकं नास्ति, कः वर्णः आगच्छति इति। इदानीम् अहं वदामि यकारः आगच्छति इति, मानसः वदति वकारः इति, आर्यन् वदति तत्र नैव भोः तत्र लकारः आगच्छति इति। तथा च भवदुक्तरीत्या वकारलकारयोः अपि प्रसक्तिः वर्तते, एवं मदुक्तरीत्या यकारस्यापि प्रसक्तिः वर्तते। तथा च कः वर्णः आयाति तत्र इति तत्र नियमः नास्ति। तथा च अनियमे नियमकारिणी खलु परिभाषा। तथा च नियमनं करोति इदं सूत्रं किमिति, प्रसङ्गे सति सदृशतमः आदेशः इति। अर्थात् प्रसङ्गे सति इत्युक्ते प्रसङ्गे सति इत्यस्य एकस्य स्थानिनः अनेक आदेशप्रसङ्गे सति, अर्थात् एकस्य स्थानी तावत् एक एव वर्तते इकारः, तस्य आदेशाः चत्वारः वर्तन्ते। तथा च तत्र अनेक आदेशप्रसङ्गे सति स्थान अर्थात् तत्र कः आगच्छति इत्युक्ते सदृशतमः आदेशः आगच्छति इत्यभिप्रायः। सदृशतमः नाम तत्र कः आगच्छति, सदृशतमः इकारस्य यत् स्थानं वर्तते, इकारस्य स्थानम् इचु यशानां तालु इति खलु, तालुस्थानम्। एवञ्च तत्र तालुस्थानकवर्णः कः वर्तते इत्युक्ते यकारः एव। तथा कुतः इचु यशानां तालु इति। तथा च यकारस्यापि तालुस्थानं वर्तते इति कृत्वा यकारः अत्यन्तसदृशः भवति।
तथा च सदृशतमत्वात् यकारः आगत्य सुद्युपास्यः इति रूपं सिद्ध्यति इत्यभिप्रायः। अवगतं वा? हा। अनन्तरम् अत्र अन्तरतमः इत्युक्तवन्तः, अर्थात् सदृशतमः इति। सदृशतमः इति उक्तवन्तः खलु। तत्र अन्तरतमः आन्तर्यं चतुर्धा, अर्थात् अन्तरतमः चतुर्धा वर्तते, चतुर्विधम्। आन्तर्यं चतुर्विधं वर्तते। तत्र आन्तर्यं चतुर्विधं नाम अहम् उदाहरणं दत्वा वदामि। तत्र आन्तर्यं चतुर्विधम् आन्तर्यं वर्तते। कः इत्युक्ते आन्तर्यम् एकः स्थानतः आन्तर्यम्, एकं स्थानतः आन्तर्यम्, अपरः अर्थतः आन्तर्यम्, अपरः गुणतः आन्तर्यम्, एवं प्रमाणतः आन्तर्यम् इति चतुर्धा विद्यते आन्तर्यं। चतुर्विधं। तथा च तस्य उदाहरणं यदि दास्यामि तर्हि स्फुटीभविष्यति। प्रथमतः स्थानतः आन्तर्यम् इत्यस्य उदाहरणं भवति दद्यत्र इति। दद्यत्र इति तत्र दधि अत्र इत्यस्ति। दधि अत्र, दधि अत्र इत्यवस्थायां तत्र दधि इत्यत्र इकारस्य इको यणचि इति सूत्रेण यण् भवति। यण् भवति नाम कः भवति? यकार वकार लकार एतेषु वर्णेषु कः भवति इत्युक्ते स्थानतः आन्तर्यं तत्र द्रष्टव्यं। स्थानतः आन्तर्यं नाम तत्र किं भवति? स्थानतः आन्तर्यं तत्र इकारस्य यकारः भवति। तथा च इकारस्य यकारः स्थानतः अन्तरतमः वर्णः भवति इति कृत्वा यकारः आगच्छति। तथा च तत्र दद्यत्र इति रूपं सिद्ध्यति इत्यभिप्रायः। एवम् अर्थतः आन्तर्यम् इत्यस्य उदाहरणं किं भवति? तृज्वत्क्रोष्टुः इति। तृज्वत्क्रोष्टुः इत्युक्ते क्रोष्टु इति शृगालार्थकः कश्चन शब्दः, शृगालार्थकः। एवञ्च तत्र क्रोष्टु इति उकारान्तः शब्दः वर्तते, उकारान्तः शब्दः। तथा च तस्य उकारान्तस्य शब्दस्य तृज्वद्भावः भवति इत्यभिप्रायः। तृज्वद्भावः नाम तृजन्तः आदेशः भवति इति। तृजन्तः आदेशः भवति इत्युक्ते तृजन्तशब्दाः नैके सन्ति। तत्र तृजन्तशब्दः नाम इदानीं पक्तृ इति वर्तते। पक्तृ पाककर्ता। तथा च पक्तृ इति शब्दः आदेशः आगच्छति वा, अथवा भोक्तृशब्दः आगच्छति वा, कर्तृशब्दः आगच्छति वा, कः शब्दः आदेशः आगच्छति इति प्रश्ने तत्र अर्थतः आन्तर्यं स्वीकरणीयम्। अर्थतः नाम यथा क्रोष्टु इति उकारान्तशब्दः वर्तते, एवमेव तृजन्तः कश्चन, तृजन्तः क्रोष्ट्रु इति कश्चन शब्दः, तस्यापि शृगालार्थकत्वमेव वर्तते। एवञ्च शृगालार्थकस्य क्रोष्ट्रु इति तृजन्तशब्दस्य तत्र सत्वात् अर्थतः आन्तर्यं कस्य? क्रोष्टु इति उकारान्तस्य यः अर्थः शृगालः अर्थः। एवमेव क्रोष्ट्रु इति ऋकारान्तः अर्थात् तृजन्तः शब्दः, तस्यापि शृगालः अर्थः। एवञ्च तत्र किं भवति? आन्तर्यम् अर्थतः आन्तर्यं क्रोष्ट्रु इति शब्दस्य वर्तते इति कृत्वा क्रोष्ट्रुशब्दः आदेशः आगच्छति इत्यर्थः। क्रोष्ट्रुशब्दः आदेशः आगच्छति। एवञ्च क्रोष्ट्रुशब्दः आदेशः आगच्छति चेत् तर्हि किं स्यात्? क्रोष्टा इत्यादि रूपाणि भवन्ति। क्रोष्टा, क्रोष्टारौ, क्रोष्टारः इत्यादि। एवम् अर्थतः आन्तर्यम् इत्यस्य उदाहरणं भवति। अवगतं वा? अनन्तरम् इदानीं गुणतः आन्तर्यम् इति कथयति। गुणतः आन्तर्यं। गुणतः आन्तर्यं नाम गुणतः आन्तर्यम् इत्यस्य उदाहरणं भवति वाग्घरिः इति। अत्र गुणतः आन्तर्यं नाम
बाह्यप्रयत्नः अत्र विवक्षितः बाह्यप्रयत्नसाम अर्थात् बाह्यप्रयत्नः तत् कथमिति ज्ञायते वाग्घरिः इत्यत्र अहं पूर्वमेव उक्तवान् यद्यपि बाह्यप्रयत्नाः आन्तरतम्यपरीक्षायाम् उपयुज्यन्ते इति पूर्वम् उक्तमासीत् स्मर्यते वा बाह्यप्रयत्नः यद्यपि आन्तरतम्य यद्यपि तत्र सवर्णसंज्ञायां न तत्र उपयोगः वर्तते परन्तु आन्तरतम्यपरीक्षायां तस्य उपयोगः वर्तते इति बाह्यप्रयत्नस्य उक्तवन्तः पूर्वं तद् अत्र इदानीं स्फुटीभविष्यति तत्र वाक् हरिः इत्यस्ति वाक् इत्यत्र ककारः वर्तते ककारः वाक् इति हरिः इत्यत्र हकारः वर्तते तत्र किं वक्ति जयोः अन्यतरस्याम् इति सूत्रं वर्तते जयपरस्य हस्य पूर्वसदृशः वर्णः आगच्छति इति पूर्वसदृशः वर्णः नाम ककारः वर्तते पूर्वसदृशः एवञ्च सवर्णः वर्णः नाम तत्र कः आयाति हकारस्थाने कः आयाति तत्र यदि स्थानं पश्यामः चेत् हकारस्य स्थानं वर्तते कण्ठस्थानम् अकुहविसर्जनीयानां कण्ठः इत्युक्तत्वात् तथा च अकारः आगच्छति उत तत्र ककार कवर्गः आगच्छति वा को वा वर्णः आगच्छति इति तत्र नियामकं नास्ति अतः तत्र स्थानसाम्यं यदि पश्यामः सर्वेषां वर्णानामपि प्रसक्तिः वर्तते अतः किं कर्तव्यं नैव भोः तत्र आभ्यन्तरप्रयत्नं पश्यामः आभ्यन्तरप्रयत्नं यदि पश्यामः तर्हि किं स्यात् तत्र आभ्यन्तरप्रयत्नं कवर्गस्य आभ्यन्तरप्रयत्नं किं वर्तते कवर्गस्य आभ्यन्तरप्रयत्नं स्पृष्टं प्रयत्नं वर्तते सत्यं खलु तत्र स्पृष्टं अर्थात् स्पर्शाक्षराणां स्पृष्टं प्रयत्नं वर्तते तथा च स्पृष्टं प्रयत्नं वर्तते इति कृत्वा तत्र स्पृष्टं प्रयत्नं कस्य वर्तते कवर्गस्य सर्वस्यापि वर्तते कवर्गस्य सर्वस्य तथा च तत्र खकारः एवं खकारः गकारः घकारः ङकारः एतेषु वर्णेषु कः वर्णः आगच्छति इति तत्र सन्देहः तथैव तिष्ठति अतः किं कर्तव्यम् इति चेत् अतः अत्र किं कर्तव्यं बाह्यप्रयत्नः कः इति द्रष्टव्यः तत्र बाह्यप्रयत्नः नाम तत् अत्र हकारः वर्तते हकारः स्थानि हकारस्य प्रयत्नं वर्तते घोषनाद संवार महाप्राणप्रयत्नः वर्तते एवञ्च घोषनाद संवार महाप्राणप्रयत्नवान् वर्तते हकारः परन्तु तस्य स्थाने गकारः वर्णः भवति चेत् गकारः भवति इति वक्तुं न शक्यते एवं ककारः अपि गकारो वा प्रथम ककारो वा आगन्तुं न शक्यते कुतः इत्युक्ते अल्पप्राणत्वात् ककारः अपि अल्पप्राणः गकारः एवं ङकारः अपि अल्पप्राणः एवञ्च अल्पप्राणप्रयत्नवन्तः ककार गकार ङकाराः आदेशाः न भवेयुः किन्तु खकारः एवं घकारः इति उभयोः अवकाशः वर्तते तत्र खकारः आयाति इति वक्तुं न शक्नुमः कुतः तस्य महाप्राणप्रयत्नसाम्येपि तत्र श्वास अघोष विवार प्रयत्न भेदात् श्वास अघोष विवार प्रयत्नं वर्तते तस्य तथा च तत्र खकारः अपि द्वितीयवर्णः अपि आदेशः न आगच्छति अपि तु कः आगच्छति इत्युक्ते तादृश एव प्रयत्नः श्वास अघोष विवार नैव घोष नाद संवार महाप्राणप्रयत्नवान् घकारः वर्तते इति कृत्वा अत्यन्तसदृशतमः एषः एव वर्णः इति कृत्वा घकारः आगत्य वाक् हरिः वाग्घरिः इति रूपं सिद्ध्यति इत्यभिप्रायः एवम् अवगतं वा एवम् अनन्तरम् इदानीं
अन्तिमः प्रमाणतः आन्तर्यम् इत्यस्य उदाहरणं। प्रमाणतः आन्तर्यं नाम तत्र प्रमाणतः आन्तर्यं तावत् एवं प्रमाणतः आन्तर्यम् इत्यस्य उदाहरणं भवति अदसोसेर्दादुदोमः इति। अदसोसेर्दादुदोमः इति अत्र किं भवति इत्युक्ते अदसोसेर्दादुदोमः इत्यत्र अदस् शब्दस्य उकारः विधीयते। अदस् शब्दस्य उकारः अदसोसेः दात् दादुदोमः इति तत्र उकारः भवति इति वक्ति। इदानीम् उदाहरणार्थम् अदस् शब्दः वर्तते। अदस् शब्दस्य प्रथमा विभक्तौ द्विवचनं किं भवति चेत् अदस् इत्यवस्थायां तत्र किं भवति औकारप्रत्ययः भवति। स्वौजसमौट् इत्यत्र सु औ इति इत्यत्र किं भवति औकारः यदा भवति तदा किं भवति औकारः भवति चेत् तदा अदौ इति रूपं भवति। अदौ एवमेव चतुर्थी विभक्तौ किं भवति तत्र अदस्मै इति सर्वनाम्नः स्मै इत्युक्तत्वात् अदशब्दात् स्मै प्रत्ययः भवति तथा च अदस्मै इति रूपं भवति। तत्र उभयत्रापि किं भवति इदानीम् उकारः विधीयते। उकारः तत्र दकारस्य मकारः अपि भवति दस्यमः इति तथा च तत्र किं भवति अदौ इत्यस्ति द्विवचने एवम् अदस्मै इत्यप्यस्ति। तत्र उभयत्रापि अनेन सूत्रेण अदसोसेर्दादुदोमः इत्यत्र दस्यमः भवति एवं तस्मात् परस्य अज्वर्णस्य उकारः भवति इति। अत्र उकारः नाम अदौ इत्यत्र औकारः वर्तते। औकारस्य कति मात्राकालिकः? औकारः कति मात्राकालिकः? द्विमात्राकालिकः। तथा च प्रमाणतः आन्तर्यं नाम मात्रतः इत्यर्थः। कीदृशमात्राकालः वर्तते तादृशमात्राकालः इति। तत् अर्थात् अत्र अदौ इत्यत्र औकारः द्विमात्राकालिकः वर्तते। अतः तत्र आदेशः यः उकारः भवति सोऽपि द्विमात्राकालिकः भवति इति कृत्वा तत्र अमू इति रूपं सिद्ध्यति। अद इत्यत्र दकारस्य मकारः तथा च औकारस्य ऊकारः आगत्य द्विमात्राकालिकः ऊकारः आगत्य अमू इति रूपं सिद्ध्यति। एवम् अदस्मै इत्यस्ति तत्रापि दकारस्य मकारः भवति तत्र दकारोत्तर अकारस्य उकारः भवति। उकारः कः भवति इति प्रश्ने तत्र वक्ति तत्र अकारः एकमात्राकालिकः वर्तते इति कृत्वा तत्रापि एकमात्राकालिकः उकारः एव आगच्छति। तथा च किं भवति अमुष्मै इति रूपं सिद्ध्यति। अमुष्मै इति। एवञ्च प्रमाणतः आन्तर्यं नाम तत्र मात्रतः आन्तर्यम् इत्यभिप्रायः। मात्राकालः अत्र विवक्षितः इति। एवम् अवगतं खलु? इदानीं चतुर्विधमपि आन्तर्यम् अभवत्। प्रथमतः आन्तर्यं तावत् स्थानतः आन्तर्यम् इत्यस्य दधि अत्र इति उदाहरणं भवति। अर्थतः आन्तर्यम् इत्यस्य उदाहरणं भवति तृज्वत् क्रोष्टुः इति। एवं गुणतः आन्तर्यम् अर्थात् बाह्यप्रयत्नतः आन्तर्यं नाम वाग्घरिः इति भवति। अनन्तरं किं वर्तते प्रमाणतः नाम मात्रतः मात्राकालतः इत्यभिप्रायः। तथा च तस्य उदाहरणं भवति अदसोसेर्दादुदोमः इति। एवम् अवगतं खलु? इदानीम् एतस्य उपरि अपि कश्चन प्रश्नः तादृश दीर्घः नास्ति, कश्चन प्रश्नः इदानीं पश्यतु। इदानीं चिङ्चयने इति धातुः वर्तते। चिङ्चयने इति धातोः तृच् प्रत्ययः भवति। तृच् प्रत्ययः इदानीं ची तृ इत्यस्ति। ची तृ
इति तृच् प्रत्यये तृ इति शिष्यते एवञ्च ची तृ इत्यस्ति ची तृ इत्यवस्थायाम् अत्र सार्वधातुक आर्धधातुकयोः इत्यनेन सूत्रेण गुणः भवति गुणः तथा च तत्र गुणः नाम गुणाक्षराणि कानि कानि गुणाक्षराणि भवन्ति गुणाक्षराणि अदेङ्गुणः इत्युक्तत्वात् अकारः एकारः ओकारः गुणाक्षराणि भवन्ति तथा च तत्र कः वर्णः आगच्छति आदेशः इति चेत् तत्र स्थानतः आन्तर्यं यदि पश्यामः इकारस्य स्थानं वर्तते तालुस्थानम् अतः तालुस्थानिकः वर्णः नाम गुणेषु कः भवति एकारः भवति एदैतोः कण्ठतालु इत्युक्तत्वात् तालुस्थानं वर्तते एकारस्य तथा च एकारः आदेशः आगच्छति इति वक्तुं शक्यते तथैव इदानीं प्रमाणतः आन्तर्यं यदि पश्यामः प्रमाणतः आन्तर्यं नाम मात्राकालतः आन्तर्यं तथा च तत्र इकारः ह्रस्वः वर्णः विद्यते तथा च गुणाक्षरेष्वपि ह्रस्वः वर्णः कः इत्युक्ते अकारः वर्तते तथा च प्रमाणतः आन्तर्यं यदि स्वीकुर्मः तर्हि अकारः आदेशत्वेन आगच्छति अवगतं वा यदि स्थानसाम्यं विवक्षां कुर्मः अर्थात् स्थानतः आन्तर्यं यदि स्वीकुर्मः तर्हि एकारः आदेशः आगच्छति यदि प्रमाणतः आन्तर्यं यदि स्वीकुर्मः तर्हि अकारः आगच्छति तत्र नियामकं नास्ति कः आगच्छति इति तदा इयं परिभाषा प्रवर्तते यत्र अनेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः इति यत्र अनेकविधम आंतर्यम अर्थात यत्र प्रसंगे सति अर्थात यत्र प्रसंगे एकस्य प्रसंगे अनेकविध आंतर्यात् तत्र कः भवति इति प्रश्ने अर्थात प्रमाणतः आंतर्यं भवति वा स्थानतः आंतर्यं भवति वा इति प्रश्ने तत्र किं भवति स्थानतः आंतर्यं स्वीकरणीयम् इति अर्थात स्थानतः नाम इदानीं तत्र ची इत्यत्र कः भवति एकारः एव यतः स्थानसाम्यं खलु विवक्षणीयं स्थानसाम्यं यदि विवक्षां कुर्मः तर्हि किं भवति एकारः आगत्य चेता इति रूपं सिद्ध्यति एवमेव स्तोता इत्यपि ष्टुञ्स्तुतौ धातुः स्तु इति वर्तते तृच् प्रत्ययः तत्रापि उकारस्य गुणः नाम कः भवति ओकारः इति कृत्वा स्तोता इति रूपं चेता स्तोता इत्यादि रूपाणि सिद्ध्यन्ति इत्यभिप्रायः अवगतं वा अस्य सूत्रस्य व्याख्यानम् अभवत् अनन्तरं सूत्रं श्वः पश्यामः भवतु हरे